ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भवमहासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भवमहासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भवमहासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भवमहासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भवमहासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भवमहासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भवमहासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय
अयोनिसम्भव महासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भव महासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भव महासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय ॐ नमो भगवते गजाननाय दर्शन्मात्रे दुःखदहनाय विदेहदेहदिगम्बराय आनन्दकन्द सच्चिदानन्दाय परमहंसाय अवधूताय मनोवाञ्छितफलप्रदाय अयोनिसम्भव महासिद्धाय गणगणगणातवोते महामन्त्राय सर्वयन्त्रमन्त्रतन्त्रस्वरूपाय सर्वसम्पूटपल्लवस्वरूपाय